मित्रलर की नमस्कार भक्ति पथम सिक्व चानल स्वागत नमो नारायण श्री तीव्रम स्त्रोत्र भास्कर कोटि भास्करल्य सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपज्ये विष्णोर्मुखोत्थानिलपुरितस्य यस्य ध्वनिर्दानवदर्पहन्त तं पाञ्चजन्यम् शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपज्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठनामाग्र कराभिमृष्ठां गदां सदाहं शरणं प्रपज्ये रक्षोसुराणां दिग्धधाराम् तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपज्ये यज्ञानि नादश्रवणाक्सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनि बाणवर्षैः शांग सदा शरण प्रपज्ये इमं हरे पंचमहायु स्थव पटेद प्रभाते प्रभाति समस्ुखा भयानि सद्या अपानि नश्यन्ति सुखानि संति वने रणे शत्रु जलाग्नि मध्ये यद्रुच्छयापत्सु महाभयेषु इदं पटनस्तोत्र मनः कुलात्मा सुखी भवेत् तत्कृत क्ष सशंखचक्रम संगं पीतांबर कौस्तुभवत्सचिन्नम्रििया समेतोज्वलशोभिततांगं विषु सदा हम शरण प्रपज्ये జలే రక్ష వారాహ స్థలే రక్షు వామన అటవ్యాం సర్వత నారసింహాతు కేశవ్రీపరమహంసపరివ్రాజకాచార్యీమంకరాచార్య విరచితం శ్రీ విష్ణు పంచాయస్తోత్రం సంపూర్ణం